Bagini start. Okay. Om Shri Gurubhyo Namaha. Harihi Om. Gurur Brahma, Gurur Vishnuhu, Guru Devo Maheshwaraha, Guru Sakshat Parabrahma, Tasmai Shri Gurave Namaha. Saraswati Namastubhyam, Varade Kamarubini, Vidyarambam Karishyami, Siddhir Bhavatu Me Sada. अथ ध्यानम् पीताम्बरङ्करविराजितशङ्खचक्र कौमोदगी सरसिजं करुण समुद्रम् राधा सहायमधिसुन्दर मन्दहासम् वातालयेश मनिशं हृति भावयामि। ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् प्रथमं दशकम् श्रीभगवन्महिमानुवर्णनम्। सान्द्रानन्दावबोधात्मकमनुपमिदम् कालदेशावधिभ्याम् निर्मुक्तम् नित्यमुक्तम् निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टम् दृष्टमात्रे पुनरुरुपुरुषार्थात्मकम् ब्रह्मतत्त्वम् तत्तावत्पादि साक्षात् गुरुपवनपुरे हन्तबाक्यम् जनानाम् एवं दुर्लभ्य वस्तुन्यपि सुलभतया हस्तलब्धेय दन्यत् तन्वा वाचा धिया वा भजति बदजनः श्रोत्रदैव स्फुटेयम् एते तावत् वयन्तु स्थिरतर मनसा विश्वपीडा बहत्यै निःशेषात्मानमेनम् गुरुपवनपुराधीश मेवाश्रयामः सत्त्वै यत् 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 तत्पराभ्यामपरिकलनतो निर्मलन् तेन तावत् भूतैर्भूतेन्द्रियैस्ते वपुरुति बहुशः श्रूयते व्यासवाक्यम् तत्स्वच्छद्वात् यदच्चादित परसुखचिद्गर्भनिर्भासरूपम् तस्मिन् धन्या रमन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहे ते निष्कम्पे नित्यपूर्णे निरवधि परमानन्द पीयूषरूपे निर्लीनानेकमुक्तावलि सुभगतमे निर्मल ब्रह्मसिन्धौ कल्लोलोल्लासतुल्यं खलु विमलतरं सत्त्वमाहुस्तदात्मा कस्मान्नो निष्कलस्त्वं सकल इति वजस्त्वत्कलास्वेव भूमन् निर्व्यापारोऽपि निष्कारणमज भजसे यत्क्रिया मीक्षणाख्याम् तेनैवोदेति लीना प्रकृतिरसति कल्पापि कल्पादिकाले तस्या संशुद्धमंशं कमपि तमति रोधायकं सत्त्वरूपम् सत्त्वं धृत्वा तदासि स्वमहिम विभव कुण्ठ वैकुण्ठरूपम् तत्ते प्रद्यग्रधाराधर ललितकला यावली केलिकारम् लावण्यस्यैकसारम् सुकृति जनदृशां पूर्णपुण्यावतारम् लक्ष्मी निःशङ्कलीला निलय नममृदस्यन्त सन्तोहमन्तः सिञ्चत् सञ्चिन्तकानां वपुरनुकलये मारुदागारणात् कष्टाते सृष्टिचेष्टा बहुतर भवकेदा वहा जीवभाजाम् इत्येवं पूर्वमालोचितमजितमया नैव मत्याभिजाने नो चेत् जीवाक् गतौ वा मधुरतरमिदं त्वद्वपुश्चित्रसात्रम् नेत्रैः श्रोत्रैश्च पीत्वा परमरससुधां बोधि पूरे रमेरन् नम्राणां सन्निधत्ते सततमपि पुरस्तैर्नभ्यर्थितानभ्यर्थान् कामानजस्रम्
वितरति परमानन्दसान्द्रां गतिं च इत्तन्निःशेषलभ्यो निरवधि कपलः पारिजातो हरे त्वम् क्षुत्रन्तं शक्रवाडी ध्रुममभिलषति यत् लशति व्यर्थमर्तिव्रजोऽयम् कारुण्यात् काममन्यन् ददति खलु भरे स्वात्मदस्त्वौ विशेषात् ऐश्वर्यादीशदेन्ये जगदि परजने स्वात्मनोऽपीश्वरस्त्वम् त्वय्युज्जैरारमन्ति प्रतिपदमधुरे चेतनास्फीतभाग्याः त्वञ्चात्मा राम ये वेत्यतुल गुणगणाधार सौरे नमस्ते ऐश्वर्यं शङ्करादीश्वर विनियमनं विश्वतेजोहराणां तेजः संहारि वीर्यं विमलमपि यशो निःस्पृहैश्चोभगीतम् अङ्गासङ्गा सदा श्रीरखिल वितसि न ग्वापि ते शङ्खवादा तत्त्वादागारवासिन् मुरहर भगवच्चप्त मुख्याश्रयोऽसि इति श्रीमन्नारायणीये श्रीभगवन्महिमानुवर्णनं नाम प्रथमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ द्वितीयं दशकं श्रीभगवत् रूपवर्णनम् सूर्यस्पर्धिकिरीटमूर्ध्वतिलक प्रोद्भासि पालान्दरम् कारुण्याकुलनेत्रमात्र हसितोल्लासं सुनासापुडम् गण्डोद्यन्मकराभकुण्डलयुगम् खण्डोज्ज्वलत्कौस्तुभम् त्वत्रूपौवनमाल्यहारपटल श्रीवत्सती ब्रह्मजे केयूराङ्गद कङ्कणोत्तममहारत्नाङ्गुलीयाङ्कित श्रीमद्बाहु चतुष्कसङ्गत गता शङ्खारि पङ्केरुहाम् काञ्चित् काञ्चन काञ्चिलाञ्चितलसत्पीताम्बरा लम्बिनीम् आलम्बे विमलाम्बुजद्युदिपदां मूर्तिं तवातिक्षितम् यत्रैलोक्यमहीयसोऽपि महितम् सम्मोहनं मोहनात् कान्तन् कान्तिनिधानतोऽपि मधुरं माधुर्यधुर्यतपि सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वद्रूपमाश्चर्यतोऽप्याश्चर्यं भुवनेन कस्य कुदुकं पुष्णाति विष्णो विभो मधुरात्मकं तव वपुः सम्प्राप्य सम्पन्मयी सा देवी परमोत्सुका चिरधरन् नास्ते स्वभक्तेष्वपि तेनास्य पदकष्टमच्युत विभो त्वत्रूपमार्णोज्ञग प्रेमस्थैर्यमयात चापलबलात् चापल्यवातोदभूत् लक्ष्मीस्तावकरामणीयकहृतैवेयं परेष्वस्तिरेत् यस्मिन्नन्यतपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते ये त्वद्ध्यानगुणानुकीर्तनरसा सक्ता हि भक्ता जनाः तेष्वेषा वसति स्थिरैव दयितप्रस्ताव दत्तातरा एवं भूतमनोज्ञतान वसुधा निश्यन्त सन्तोहनम् त्वत्रूपं परचिद्रसायनमयं चेतोहरं शृण्वताम् सद्यः प्रेरयते मदिं मदयते रोमाञ्चयत् यङ्गकम् व्यासिञ्चत्यपि शीतबाष्पविसरैरानन्द मूर्छोद्भवैः एवं भूततया हि भक्त्यभिहितो योगः स योगत्वयात् कर्मज्ञानमयाद् वृषोत्तमतरो योगीश्वरैर्गीयते सौन्दर्यैकरसात्मके त्वयि खलु प्रेम प्रकर्षात्मिका भक्तिर्निश्रममेव विश्वपुरुषैर्लभ्या रमावल्लभ निष्कामन्नियतस्वधर्मचरणं
यत्कर्म योगाभिधम् तद्दूरेत्य फलै यदौपनिषद ज्ञानोपलभ्यम् पुनः तत्त्वव्यक्ततया सुदुर्गमतरम् चित्तस्य तस्माद् विभो त्वत्प्रेमात्मक भक्तिरेव सततम् स्वादीयसी श्रेयसी अत्यायासकराणि कर्म पटलान्याचर्य निर्यन्मलाः बोधे भक्तिपदे तवाप्युचित तामायान्ति किं तावता क्लिष्ट्वा तर्कपते परन्तव वपुर्ब्रह्माख्यमन्ये पुनः चित्ताद्रत्वमृते विचिन्त्य बहुभिः सिद्ध्यन्ति जन्मान्तरैः त्वद्भक्तिस्तु कदा रसामृतजरी निर्मज्जनेन स्वयं सिद्ध्यन्ति विमलप्रबोधपदवी मक्लेशतस्तन्वती सद्यः सिद्धिकरी जयत्यै विभो सैवास्तु मे त्वत्पद प्रेम प्रौढिरसाद्रता धृतधरम् वातालयादीश्वर इति श्रीमन्नारायणीये श्रीभगवद्रूपवर्णनं नाम द्वितीयं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ तृतीयं दशकं भक्तस्वरूपवर्णनं भक्तिप्रार्थना च पठन्तो नामानि प्रमदभरसिन्धौ निपतिताः स्मरन्तो रूपन्ते वरद कथयन्तो गुणकथाः चरन्तो ये भक्ताः त्वयि खलु रमन्ते परममून् अहं धन्यान् मन्ये समधिगत सर्वाभिलषितान् गदक्लिष्टं कष्टं तव चरणसेवा रसभरेऽप्यनासक्तं चित्तं भवति बद विष्णो कुरुदयाम् भवत्पादाम्भोजस्मरणरसिको नाम निवहान् अहं गायं गुहचन विवत्यामि विजने कृपा ते जाता चेत् किमिव न हि लभ्यन् धनुभृदाम् मदीय क्लेशौघ प्रशमन दशा नाम कियती न के लोकेऽस्मिन् न निशमयि शोकाभिरहिताः भवद्भक्ता मुक्ता सुगतिमसक्ता वितदते मुनिप्रौढारूढा जगदि खलु गूढात्मकदयः भवत्पादाम्भोजस्मरणविरजो नारद मुखाः चरन्तीश स्वैरं सतत परिनिर्बाध परचित् सदानन्दाद्वैत प्रसर परिमग्ना किमपरम् भवद्भक्तिस्पीता भवतु मम सैव प्रशमये अशेष क्लेशौघन् न खलु हृदि सन्देहकणिका न चेत् व्यासस्योक्तिस्तव च वचनन्नैगमवचः भवेन्मिथ्यारत्या पुरुषवचनप्रायमखिलम् भवद्भक्तिस्तावत् प्रमुखमधुरा त्वद्गुणरसात् किमप्यारूढा चेत् अखिल परितापप्रशमनी पुनश्चान्दे स्वान्दे विमल परिबोधोदयमिलन् महानन्दाद्वैतन् तिषति किमतः प्रार्थ्यमपरम् विधूय क्लेशान् मे कुरु चरणयुग्मन् धृतरसम् भवेत् क्षेत्र प्राप्तौ करमपि च ते पूजनविधौ भवन्मूर्त्यालोके नयनमतते पादतुलसी परिघ्राणे क्राणं श्रवणमपि ते चारुचरिते प्रभूता दिव्याधिप्रसभचलिते मामकहृति त्वदीयं तद्रूपं परमसुख
परमसुखचिद्रूपमुदीयात् उदञ्चत् रोमाञ्चो गलित बहुहर्षाश्रु निवहः यथा विस्मर्यासं दुरुपशमपीड परिभवान् मरुद्गेहादीश त्वयि खलु पराञ्चोऽपि सुखिनः भवत्स्नेही सोऽहं सुबहु परितप्ये च किमिदम् अकीर्तिस्ते मा भूद् वरद गदभारं प्रशमयन् भवद्भक्तोत्कंसं चडिदि कुरु मां कंसदमनः किमुक्तैर्भूयोभिस्तव हि करुणा यावदुदीयात् अहन्तावद्देव प्रहित विविधार्थ प्रलपितः पुरक्लिप्ते बाधे वरद तव नेष्यामि दिवसान् यथा शक्ति व्यक्तन् नतिनुति निषेवा विरचयन् इति श्रीमन्नारायणीये भक्तस्वरूपवर्णनं भक्तिप्रार्थनाचेति तृतीयं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते